नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषास्त्रे विग्रहयोगस्य फलमेव वयं चर्चां कुर्मः। अत्र चन्द्रकुजयोगः वयं पठामः। कूटस्त्र्यासवकुम्भवन्यमशिवं मातु सवक्रः शशी। अस्मिन् श्लोके प्रथमभागः एव एषः। सवक्रः शशी वक्रेण सह वर्तते इति सवक्रः। वक्रः इत्यस्य कुजः इत्यर्थः। कुजेन सहितः शशी चन्द्रः अत्र विग्रहयोगे कीदृशं नरं जनयति? कूटस्त्र्यासवकुम्भपण्यं मातुः अशिवं नरं जनयति। सः मातुः अशिवं भवति। सः नीचकर्मणि व्यापृतः सन् स्वमातुः अशिवम् अमङ्गलं जनयति। सः कूटस्त्री आसव कुम्भ पण्यकृत् भवति। कूटः इत्यस्य कपटवान् इत्यर्थः। सः कपटयुक्तः भवति। अत्र कूटशब्देन उपनिषत्सु निषिद्ध मारणोच्चाटनकर्मसु निरतः भवति इत्यर्थः। कूटशब्देन एषः अर्थः स्वीकरोति सः परेषां वञ्चयिता भवति इति च अर्थः। स्त्रीशब्देन अत्र नारीसहकृतकर्माणि इत्यर्थः सूच्यते। सः स्त्रीसहकृतव्यापारेषु व्यापृतः भवति। आसवः इत्यस्य मद्यमित्यर्थः। सः मद्यसम्बन्धिनि क्रियासु व्यापृतः अस्ति। सः कुम्भपण्यश्च भवति। सः पात्रादीनां कर्मसु व्यापारेषु च तत्परः। अस्य क्रय विक्रय कर्मसु व्यापृतः भवति इति च अर्थः। अर्थात् एषः योगः समीचीनयोगः इति न वक्तुं शक्यते। धन्यवादः।